ॐ श्री गणेशाय नमः। अथाष्टत्रिंशोऽध्यायः। ऋष्यौचः। धन्योऽसि कृतकृत्योऽसि जीवितं सफलं तव यच्छाम्यसि नस्तात महेश्वर कथां शुभां बहुभिश्चिर्षिभिः सूत श्रुतं यद्यपि वस्तु सत् सन्देहो न गतोऽस्माकं तदेतत्कथयामि ते केन व्रतेन सन्तुष्टः शिवो यच्छति सत्सुखम् कुशलशिवप्रीते त्वं तस्मात् पृच्छामहे वयम् भुक्तिमुक्तिक्षलभ्येत भक्त्येन व्रतेन वे तद्वद् त्वां विशेषेण व्यासशिष्य नमोऽस्तु ते सुतुवाच सम्यक् पृश्ममृषिश्रेष्ठा भवद्विकर्णात्मिभिः स्मृत्वा शिवपदाम्भोजं कथयामि यथा श्रुतं यथा भवती पृच्छेत तथा पृष्ठं हि त्वद्वेदसा हरिनाशिव्या चैव तथा वै शङ्करं प्रति किस्मिंश्चित्संज्ञेतेस्तु पृष्ठं च परमात्मने केन श्रुतेन सन्तुष्टो भुक्तिमुक्तिं च यच्छसि इति पृष्टस्तदा तेस्तु हरिणा तेन वेतदा तदहं कथयाम्यद्य शृण्वतां पापहारकम् शिव उवाच भूरि व्रतानि मे सन्ति भुक्तिमुक्तिप्रदानि च मुख्यानि तत्र ज्ञेयानि दश संज्ञानि तानि वे दशशैव व्रतान्याहुजा बला बाल श्रुतिपारगाः तानि व्रतानि यत्तिनेन कार्याण्येव द्विजे सदा प्रत्यक्षमयामप्रयत्नेन कर्तव्यं नक्तभोजनं काललाष्टमया विशेषेण हरे त्याज्यं हि भोजनम् एकादश्यां सितायां तु त्याज्यं विष्णो हि भोजनम् असीतायां तु भोक्तव्यं नक्तमभ्यचर्यमां हरे त्रयोदश्यां सितायां तु त्रयोदश्यां सितायां तु कर्तव्य निशिभोजनम् असीतायां तु भूतायां तन्न कार्यशिव्रते निशीयत्नेन कर्तव्यं भोजनं सोमवासरे उभयो पक्षो विष्णो स्वसर्वसिंशिव तत्परे व्रतेषु सर्वेषु सेवा भोज्या प्रयतन्तः यथा शक्ति द्विजश्रेष्ठा व्रतसम्पूर्ति हेतवे व्रतान्येतानि नियमात् कर्तव्यानि द्विजन्मभिः व्रतान्येतानि तु त्यक्त्वा जायन्ते तस्करा द्विजा मुक्तिमार्गप्रवीणेक्ष कर्तव्यं नियमादिति मुक्तेस्तु प्रापकं चैव चतुष्टयमुदाहतं शिवाचन रुद्रजप उपवासः शिवाल्ये वाराणस्यां च मरणं मुक्तिरेषा सनातनी
अष्टमी सोमवारे च कृष्णपक्षे चतुर्दशी शिवतुष्टिकरं चैत्र नात्र कार्या विचारणा चतुर्षवपि बलिष्ठं हि शिवोर्वरात्रिव्रतं त्रिव्रतं हरे तस्मात् देव कर्तव्यं भुक्तिमुक्तिफलेप्सुभिः एतस्माच्च वृतादन् न यत्रास्ति नृणां हित्वावहम् एतद्वृतं तु सर्वेषां धर्मसाधनमुत्मम निष्कामानां सकामानां सर्वेषां च नृणां तथा वर्णानामाश्रमाणां च श्रीबालानां तथा हरे दासानां दासिकानां च देवादीनां तथैव च शरीरिणां च सर्वेषां हितमेतद्रवतं वरम् माधस्य हसिते पक्षे विशिष्टा सातिकीर्तिता निशीथव्यापिनी ग्राहा हत्याकोटिविनाशिनी तदीने चैव यत्कार्य प्रातरारभ्य केशव श्रूयतां तन्मनो दत्त्वा सुभृत्या कथयामि ते प्रार्थरूथाय मेधावी परमानन्दसंयुक्तः समाचरे नित्यकृतं सनादिकमतन्द्रित शिवालये ततो गत्वा पूजयित्वा यथाविधि नमस्कृत्य शिवं पश्चात् सङ्कल्पं सम्यगाचरेत् देवदेव महादेव नीलकण्ठ नमोऽस्तु ते कतुर्मीच्छाम्यहं देव शिवरात्रिव्रतं तव तव प्रभाव एवेश निर्विघ्नेन भवेदिति कमाधा शत्रवो मां वे पीडां कुर्वन्तु नैव हि एवं सङ्कल्पमास्थाय पूजाद्रव्यं समाहरेत् सुस्थले चैव यलिङ्गं प्रसिद्धं चागमेषु वे रात्रौ तत्र स्वयं गत्वा सम्पादविधिमुत्मम शिवस्य दक्षिणे भागे पश्चिमे वा स्थले शुभे निधाय चैव यद्द्रव्यं पूजाथ शिवसन्निधौ पुनः स्नाय तदा तत्र विधिपूर्वनरोत्तमः परिधाय शुभं वस्त्रमन्तवास शुभं तथा आचम्य च त्रिवारं हि पूजारम्भं समाचरेत् यस्य मन्त्रस्य यद्द्रव्यं तेन पूजां समाचरेत् अमन्त्रकं न कर्तव्यं पूजनं तु हरस्य च गौत गीते वार्धस्तथा नृत्ये भक्तिभावसंनिवते पूजनं प्रमथे प्रथमे यामे कृत्वा मन्त्रं जपेद बुधः पार्थिवं च तदा श्रेष्ठं विद्यानमन्त्रवाण्यदि कृत्यन्नित्यक्रिय पश्चात् पार्थवीं च समच्छेत प्रथमं पार्थिव पश्चात् स्थापनमाचरेत् स्तोत्रे नानाविधे देवं तोषेद वृषभध्वजम् महात्म्यं व्रतसम्भूतं
पठितव्यं सुधीमता श्रोतव्यं भक्तव्येन वर्तसम्पूर्तिकाम्यया चतुष्वर्पिचायामेषु मूर्तीनां च चतुष्टयं कृत्वा वाहन् पूर्वहि विसर्गावधिविक्रमात् कार्यजागरणं प्रीत्या महोत्सवसन्निवृत्तं प्रातः स्नात्वा पुनस्तत्र स्थापयेत् पूज्येत् शिवम् ततः सम्प्रार्थयेत् शम्भुं नतस्कन्धकृतायि कृतसम्पूर्णव्रतको नत्वा तं च पुनः पुनः नियमो यो महादेव कृतश्चैव त्वदाज्ञा विसृज्यते मया स्वामी निवृत्तं जातमनुत्ममं व्रतेनानेन देवेश यथाशक्ति कृतेन च सन्तुष्टो भव सर्वात् कृपामाकुरु ममोपरि पुष्पालिं शिवे दत्त्वा दधादानं यथाविधि नमस्कृत्य शिवायेव नियमं तं विसर्जये यथाशक्ति द्विजाच्छेवा न्यन्तिनक्ष विशेषतः भोजयित्वा सुसन्तोष्य स्वयं भोजनमाचरेत् यामे यथा पूजा कार्यभक्तवरे हरे शिवरात्रो विशेषेण तामहं कथयामि ते प्रथमे चैव यामे च स्थापितं पार्थिवं हरे पूज्येत परया भक्त्या सुपचारेरनिकेश पञ्चदव्येक्ष प्रथमं पूजनीयो हर सदा तस्य च मन्त्रेण पृथग् द्रव्यं समप्येत तच द्रव्यं समप्येव जलधारां ददेत वै पश्चाच्च जलाधार विद्रव्याण युतारयेदबुधः शतमष्टोत्तरं मन्त्रं पठित्वा जलधारया पूज्ये च शिवं तत्र निर्गुणं गुरुरूपिणं गुरुदत्तेन मन्त्रेण पूजये द्रववृषभध्वजम् अन्यथा नामन्त्रेण पूज्ये द्वे सदाशिवम् चन्दनेन विचित्रेण तङ्गडुले शाप्य खण्डिते कृष्णश्चैव तिले पूजा कार्यशम्भो परात्मना पुष्पेक्ष शतपत्रेक्ष करवीरेस्तथा पुनः अष्टभिन्नमन्त्रेश्च पर्येत पुष्पाणि शङ्करे भव सर्वस्थता रुद्र पुनः पशुपतिस्तथा उग्रो महांस्तथा भीम ईशानदिति तानि वे श्रीपूर्वेक्ष चतुर्थय न ते नामभिपूज्ये शिवम् पश्चादूतधूपं च दीपं च नैवेद्यं च ततः परम् आधियामे च नैवेद्यं पकाननं कारये बुधः अधा च श्रीफलं दत्त्वा ताम्बूलं च निवेदयत् नमस्कारं ततो ध्यानं जपः प्रोक्तो गुरो मनो अन्यथा
पञ्चवर्णेन तोषयेतेन शङ्करम् धेनुमुद्रा धेनमुद्रां प्रदर्श्याथ सुजले स्थपनं चरेत् पञ्च पञ्चब्राह्मणभोजं च कल्पयेद्वे यथा बलम् महोत्सर्गक्षकर्तव्यो यावधामो भवेदिह ततः पूजाफलं तस्मै निवेद च विसर्जयेत् पुनीद्वितीयामे च सङ्कल्पं सुस्माचरेत् अथ वेकदेव सङ्कल्पय कुर्यात् पूजां तथा विधाम् द्रव्ये पूर्वस्थता पूजां कृत्वा धारां समर्पयेत् पूर्वस्थितविशेषाथ कमले पूज्ये शिवम् पूर्वस्थितविशेषाथ कमले पूज्ये शिवम् बिल्व बिल्वपत्रे विशेषेण पूज्येत परमेश्वरम् अद्य च बीजपूरेण नैवेद्यं पायसं तथा मन्त्रावृत्तिस्तु द्विगुणा पूर्वतोऽपि जनार्दन तत्स च ब्राह्मणामहि भोजसङ्कल्पमाचरेत् आन्त्यत् सर्व तथा कुर्यादवाच द्वितीयावधि या मे प्राप्ते तृतीये च पूर्ववत् पूजनं चरेत् यवस्थाने च गोधूमा पुष्पार् पुष्पाकर् पुष्पार्कभवनी च धूपेश्च विधिधेस्तत्र दीपे नानाविधेरपि नैवेद्यापूपके विष्णो शाकेन नानाविधेरपि कृत्वेवं चार्थकपूररारातिकविधिं चरेत् अधर्य च दाण्ड्यमं दधाद द्विगुणं जपमाचरेत् ततश्च ब्रह्मभोजस्य सङ्कल्पं च सज्जनम् उत्सवं पूर्ववर्तुवत् कुर्यात् धावधामावधि भवेत् या मे चतुर्थे सम्प्राप्ते कुर्यात्तस्य विसर्जनम् प्रयोगादि पुनः कृत्वा पूजां विधिवदाचरेत् मासे प्रियङ्गुभिमुद्रके सप्तधान्यस्तथा भवथवा शङ्खिपुष्पे बिल्वपत्रे पूज्येत परमेश्वरम् नैवेद्यं तत्र दधाद्वे मधुरे विधिधेरपि अथवा चैवमाशानने सतोष्य ये च सदाशिवम् अर्धध्यात् कदल्याश्च फलेनेवाथवा हरे विविधेश्च फलेश्चैव दधाधर्य शिवाय च पूर्वतो द्विगुणं कुर्यान् मन्त्रजापं नरोन्मः सङ्कल्पं ब्रह्मा भोजस्य यथाशक्ति चरेदभूत् गीते वादस्तथा नृत्ये नयत कालं च भक्तिताम् महोत्सवे भक्तजनेय वत्सयादरुणोदया उद्ये च तथा जाते पुनः सन्तावचरीक्षणम्
नानापूजोपहारेश्च स्वाभिषेकमुत्थाचरेत् नानाविधानि दानानि भोज्यं च विविधं तथा ब्राह्मणानां यतीनां च कर्तव्यं यामसंज्ञया शङ्कराय नमस्कृत्य पुष्पाञ्जलिमथाचरेत् प्रार्थयेत सुस्तुतिं कृत्वा मन्तरेत विचक्षण तावतस्त्वदृतप्राण स्तवचितोऽहं सदा कृण कृपानिधे इति ज्ञात्वा यथा योग्यं तथा कुरु अज्ञानाधिवा ज्ञानाजपपूजादिकं मया कृपानिधि तवाज्ञात् वेव भूतनाथ प्रसीद मे अनेनेवोपवासेन यज्जातं फलमेव च तेनेव प्रियतां देव शङ्कर सुखदायक कुले मम महादेव भजनं तेस्तु सर्वदा मा भूतस्य कुले जन्म यत्र त्वं न हि देवता पुष्पाञ्जलिं समप्येवं तिलकाशीष एव च गृहीयाद ब्रह्माणेभ्यस्ततः शम्भु विसर्जयेत् एवं वृतं कृतं येन तस्माददुरोहरो नहि न शक्यते फलं वक्तुं नादेयं विधते मम अनायासत्य चेद्वे कृतं व्रतमिदं परं तस्य विमुक्तिबीजं च जातं नात्र विचारणा प्रतिमान् स व्रतं चैव कर्तव्यं भक्तितो नरे उधापा उधापन्विधि पश्चात् कृत्वा सान् फलं लभेत् वृतस्य कर्णानूनं शिवोऽहं सर्वदुःखः दधि भुक्तिं च मुक्तिं च सर्वमेवाचितं फलम् सुदुवाच इति शिववचनं निस्मय विष्णुभित्तरमधुत्मा जगाधाम तदनु व्रतमुत्तमं जनेषु समचरदात्महितेषु चैतदेव कदाचिच्चिन्नारदायाथ शिवरात्रिव्रतनित्वदम् भुक्तिमुक्तिप्रदं दिव्यं कथयामास केशवः इति श्री शिव महापुराणे चतुर्थ्या कोटिरुद्रसंहित्या व्याधेश्वर महात्म्य शिवरात्रि वर्त महिम मणिरूपणं नामाष्टत्रिंशोऽध्यायः ॐ नमः शिवाय शिवजी सदा सहाय ॐ नमः शिवाय गुरुजी सदा सहाय जय गुरुजी की